शरण्यः सर्वतनयः सर्वाणि प्रियनन्दनः शरकाननसम्भूतः शर्वरीशमुखस्य महः शङ्करः शरणत्राता शशाङ्कमुकुटोज्ज्वलः शर्मदः शङ्खकण्ठश्च शरकार्मुकहेतिभृत् शक्तिधारी शक्तिकरः शतकोट्यर्कपाटलः शमदः शतुरुद्रस्तः शतमन्मथविग्रहः रणग्रणीरक्षणक्रुद्रक्षो बलविमर्दनः रहस्यज्ञो रतिकरो रक्तचन्दनलेपनः रत्नधारी रत्नभूषो रत्नकुण्डलमण्डितः रक्ताम्बरो रम्यमुखो रविचन्द्राग्निलोचनः रमाकलत्रजामाता रहस्यो रघुपूजितः रसकोणान्तरालस्तो रजो मूर्तिरतिप्रदः वसुदो वटुरूपश्च वसन्तऋतुपूजितः वलवैरिसुतानाथो वनजाक्षो वराकृतिः वक्रतुण्डानुजो वत्सो वरदाभयहस्तकः वत्सलो वर्षकारश्च वसिष्ठादिप्रपूजितः वणिग्रूपो वरेण्यश्च वर्णाश्रमविधायकः वरदो वज्रबृन्वन्द्यो वन्दारुजनवत्सलः नकाररूपो नलिनो नकारयुतमन्त्रकः नकारवर्णनिलयो नन्दनो नन्दिवन्दितः नटेशपुत्रो नम्रभ्रूर्नक्षत्रग्रहनायकः नगग्रनिलयो नम्यो नमद्भक्तफलप्रदः नवनागो नगहरो नवग्रहसुवन्दितः नववीराग्रजो नव्यो नमस्कारस्तुतिप्रियः भद्रप्रदश्च भगवान् भवारण्यदवानलः भवोद्भवो भद्रमूर्ति भर्त्सितासुरमण्डलः भयापहो भर्गरूपो भक्ताभीष्टफलप्रदः भक्तिगम्यो भक्तनिधिर्भयक्लेशविमोचनः भरतागमसुप्रीतो भक्तो भक्तार्तिभञ्जनः भयकृद्भरताराध्यो भरद्वाजऋषिस्तुतः वरुणो वरुणाराध्यो वलरातिमुखस्तुतः वज्रशक्त्यायुधोपेतो वरो वक्षस्थलोज्ज्वलः वस्तुरूपो वसिध्येयो वलित्रयविराजितः वक्रालको वलयधृत् वलत्पीताम्बरोज्ज्वलः वचोरूपो वचनदो वचोतीतचरित्रकः वरदो वश्यफलदो वल्लीदेवी मनोहरः शरण्यः सर्वतनयः सर्वाणि प्रियनन्दनः शरकाननसम्भूतः शर्वरीशमुखस्य महः शङ्करः शरणत्राता शशाङ्कमुकुटोज्ज्वलः शर्मदः शङ्खकण्ठश्च शरकार्मुकहेतिभृत् शक्तिधारी शक्तिकरः शतकोट्यर्कपाटलः शमदः शतुरुद्रस्तः शतमन्मथविग्रहः रणग्रणीरक्षणक्रुद्रक्षो बलविमर्दनः रहस्यज्ञो रतिकरो रक्तचन्दनलेपनः रत्नधारी रत्नभूषो रत्नकुण्डलमण्डितः रक्ताम्बरो रम्यमुखो रविचन्द्राग्निलोचनः रमाकलत्रजामाता रहस्यो रघुपूजितः रसकोणान्तरालस्तो रजो मूर्तिरतिप्रदः वसुदो वटुरूपश्च वसन्तऋतुपूजितः
बलवैरिसुतानाथो वनजाक्षो वराकृतिः वक्रतुण्डानुजो वत्सो वरदाभयहस्तकः वत्सलो वर्षकारश्च वसिष्ठादिप्रपूजितः वणिग्रूपो वरेण्यश्च वर्णाश्रमविधायकः वरदो वज्रबृन्वन्द्यो वन्दारुजनवत्सलः नकाररूपो नलिनो नकारयुतमन्त्रकः नकारवर्णनिलयो नन्दनो नन्दिवन्दितः नटेशपुत्रो नम्रभ्रूर्नक्षत्रग्रहनायकः नगग्रनिलयो नम्यो नमद्भक्तफलप्रदः नवनागो नगहरो नवग्रहसुवन्दितः नववीराग्रजो नव्यो नमस्कारस्तुतिप्रियः भद्रप्रदश्च भगवान् भवारण्यदवानलः भवोद्भवो भद्रमूर्ति भर्त्सितासुरमण्डलः भयापहो भर्गरूपो भक्ताभीष्टफलप्रदः भक्तिगम्यो भक्तनिधिर्भयक्लेशविमोचनः भरतागमसुप्रीतो भक्तो भक्तार्तिभञ्जनः भयकृद्भरताराध्यो भरद्वाजऋषिस्तुतः वरुणो वरुणाराध्यो वलरातिमुखस्तुतः वज्रशक्त्यायुधोपेतो वरो वक्षस्थलोज्ज्वलः वस्तुरूपो वसिध्येयो वलित्रयविराजितः वक्रालको वलयधृत् वलत्पीताम्बरोज्ज्वलः वचोरूपो वचनदो वचोतीतचरित्रकः वरदो वश्यफलदो वल्लीदेवी मनोहरः शरण्यः सर्वतनयः सर्वाणि प्रियनन्दनः शरकाननसम्भूतः शर्वरीशमुखस्य महः शङ्करः शरणत्राता शशाङ्कमुकुटोज्ज्वलः शर्मदः शङ्खकण्ठश्च शरकार्मुकहेतिभृत् शक्तिधारी शक्तिकरः शतकोट्यर्कपाटलः शमदः शतुरुद्रस्तः शतमन्मथविग्रहः रणग्रणीरक्षणकृद्रक्षो बलविमर्दनः रहस्यज्ञो रतिकरो रक्तचन्दनलेपनः रत्नधारी रत्नभूषो रत्नकुण्डलमण्डितः रक्ताम्बरो रम्यमुखो रविचन्द्राग्निलोचनः रमाकलत्रजामाता रहस्यो रघुपूजितः रसकोणान्तरालस्तो रजो मूर्तिरतिप्रदः वसुदो वटुरूपश्च वसन्तऋतुपूजितः बलवैरिसुतानाथो वनजाक्षो वराकृतिः वक्रतुण्डानुजो वत्सो वरदाभयहस्तकः वत्सलो वर्षकारश्च वसिष्ठादिप्रपूजितः वणिग्रूपो वरेण्यश्च वर्णाश्रमविधायकः वरदो वज्रबृन्वन्द्यो वन्दारुजनवत्सलः नकाररूपो नलिनो नकारयुतमन्त्रकः नकारवर्णनिलयो नन्दनो नन्दिवन्दितः नटेशपुत्रो नम्रभ्रूर्नक्षत्रग्रहनायकः नगग्रनिलयो नम्यो नमद्भक्तफलप्रदः नवनागो नगहरो नवग्रहसुवन्दितः नववीराग्रजो नव्यो नमस्कारस्तुतिप्रियः भद्रप्रदश्च भगवान् भवारण्यदवानलः भवोद्भवो भद्रमूर्ति भर्त्सितासुरमण्डलः भयापहो भर्गरूपो
भक्ताभीष्टफलप्रदः भक्तिगम्यो भक्तनिधिर्भयक्लेशविमोचनः भरतागमसुप्रीतो भक्तो भक्तार्तिभञ्जनः भयकृद्भरताराध्यो भरद्वाजऋषिस्तुतः वरुणो वरुणाराध्यो वलरातिमुखस्तुतः वज्रशक्त्यायुधोपेतो वरो वक्षस्थलोज्ज्वलः वस्तुरूपो वसिध्येयो वलित्रयविराजितः वक्रालको वलयधृत् वलत्पीताम्बरोज्ज्वलः वचोरूपो वचनदो वचोतीतचरित्रकः वरदो वश्यफलदो वल्लीदेवी मनोहरः शरण्यः सर्वतनयः सर्वाणि प्रियनन्दनः शरकाननसम्भूतः शर्वरीशमुखस्य महः शङ्करः शरणत्राता शशाङ्कमुकुटोज्ज्वलः शर्मदः शङ्खकण्ठश्च शरकार्मुकहेतिभृत् शक्तिधारी शक्तिकरः शतकोट्यर्कपाटलः शमदः शतुरुद्रस्तः शतमन्मथविग्रहः रणग्रणीरक्षणक्रुद्रक्षो बलविमर्दनः रहस्यज्ञो रतिकरो रक्तचन्दनलेपनः रत्नधारी रत्नभूषो रत्नकुण्डलमण्डितः रक्ताम्बरो रम्यमुखो रविचन्द्राग्निलोचनः रमाकलत्रजामाता रहस्यो रघुपूजितः रसकोणान्तरालस्तो रजो मूर्तिरतिप्रदः वसुदो वटुरूपश्च वसन्तऋतुपूजितः वलवैरिसुतानाथो वनजाक्षो वराकृतिः वक्रतुण्डानुजो वत्सो वरदाभयहस्तकः वत्सलो वर्षकारश्च वसिष्ठादिप्रपूजितः वणिग्रूपो वरेण्यश्च वर्णाश्रमविधायकः वरदो वज्रबृन्वन्द्यो वन्दारुजनवत्सलः नकाररूपो नलिनो नकारयुतमन्त्रकः नकारवर्णनिलयो नन्दनो नन्दिवन्दितः नटेशपुत्रो नम्रभ्रूर्नक्षत्रग्रहनायकः नगग्रनिलयो नम्यो नमद्भक्तफलप्रदः नवनागो नगहरो नवग्रहसुवन्दितः नववीराग्रजो नव्यो नमस्कारस्तुतिप्रियः भद्रप्रदश्च भगवान् भवारण्यदवानलः भवोद्भवो भद्रमूर्ति भर्त्सितासुरमण्डलः भयापहो भर्गरूपो भक्ताभीष्टफलप्रदः भक्तिगम्यो भक्तनिधिर्भयक्लेशविमोचनः भरतागमसुप्रीतो भक्तो भक्तार्तिभञ्जनः भयकृद्भरताराध्यो भरद्वाजऋषिस्तुतः वरुणो वरुणाराध्यो वलरातिमुखस्तुतः वज्रशक्त्यायुधोपेतो वरो वक्षस्थलोज्ज्वलः वस्तुरूपो वसिध्येयो वलित्रयविराजितः वक्रालको वलयधृत् वलत्पीताम्बरोज्ज्वलः वचोरूपो वचनदो वचोतीतचरित्रकः वरदो वश्यफलदो वल्लीदेवी मनोहरः शरण्यः सर्वतनयः सर्वाणि प्रियनन्दनः शरकाननसम्भूतः शर्वरीशमुखस्य महः शङ्करः शरणत्राता शशाङ्कमुकुटोज्ज्वलः
शर्मदः शङ्खकण्ठश्च शरकार्मुकहेतिभृत् शक्तिधारी शक्तिकरः शतकोट्यर्कपाटलः शमदः शतुरुद्रस्तः शतमन्मथविग्रहः रणग्रणीरक्षणकृद्रक्षो बलविमर्दनः रहस्यज्ञो रतिकरो रक्तचन्दनलेपनः रत्नधारी रत्नभूषो रत्नकुण्डलमण्डितः रक्ताम्बरो रम्यमुखो रविचन्द्राग्निलोचनः रमाकलत्रजामाता रहस्यो रघुपूजितः रसकोणान्तरालस्तो रजो मूर्तिरतिप्रदः वसुदो वटुरूपश्च वसन्तऋतुपूजितः बलवैरिसुतानाथो वनजाक्षो वराकृतिः वक्रतुण्डानुजो वत्सो वरदाभयहस्तकः वत्सलो वर्षकारश्च वसिष्ठादिप्रपूजितः वणिग्रूपो वरेण्यश्च वर्णाश्रमविधायकः वरदो वज्रबृन्वन्द्यो मन्दारुजनवत्सलः नकाररूपो नलिनो नकारयुतमन्त्रकः नकारवर्णनिलयो नन्दनो नन्दिवन्दितः नटेशपुत्रो नम्रभ्रूर्नक्षत्रग्रहनायकः नगग्रनिलयो नम्यो नमद्भक्तफलप्रदः नवनागो नगहरो नवग्रहसुवन्दितः नववीराग्रजो नव्यो नमस्कारस्तुतिप्रियः भद्रप्रदश्च भगवान् भवारण्यदवानलः भवोद्भवो भद्रमूर्ति भर्त्सितासुरमण्डलः भयापहो भर्गरूपो भक्ताभीष्टफलप्रदः भक्तिगम्यो भक्तनिधिर्भयक्लेशविमोचनः भरतागमसुप्रीतो भक्तो भक्तार्तिभञ्जनः भयकृद्भरताराध्यो भरद्वाजऋषिस्तुतः वरुणो वरुणाराध्यो वलरातिमुखस्तुतः वज्रशक्त्यायुधोपेतो वरो वक्षस्थलोज्ज्वलः वस्तुरूपो वसिध्येयो बलित्रयविराजितः वक्रालको वलयधृत् वलत्पीताम्बरोज्ज्वलः वचोरूपो वचनदो वचोतीतचरित्रकः वरदो वश्यफलदो वल्लीदेवी मनोहरः शरण्यः सर्वतनयः सर्वाणि प्रियनन्दनः शरकाननसम्भूतः शर्वरीशमुखस्य महः शङ्करः शरणत्राता शशाङ्कमुकुटोज्ज्वलः शर्मदः शङ्खकण्ठश्च शरकार्मुकहेतिभृत् शक्तिधारी शक्तिकरः शतकोट्यर्कपाटलः शमदः शतुरुद्रस्तः शतमन्मथविग्रहः रणग्रणीरक्षणकृद्रक्षो बलविमर्दनः रहस्यज्ञो रतिकरो रक्तचन्दनलेपनः रत्नधारी रत्नभूषो रत्नकुण्डलमण्डितः रक्ताम्बरो रम्यमुखो रविचन्द्राग्निलोचनः रमाकलत्रजामाता रहस्यो रघुपूजितः रसकोणान्तरालस्तो रजो मूर्तिरतिप्रदः वसुदो वटुरूपश्च वसन्तऋतुपूजितः बलवैरिसुतानाथो वनजाक्षो वराकृतिः वक्रतुण्डानुजो वत्सो वरदाभयहस्तकः वत्सलो वर्षकारश्च वसिष्ठादिप्रपूजितः
वणिग्रूपो वरेण्यश्च वर्णाश्रमविधायकः वरदो वज्रबृन्वन्द्यो वन्दारुजनवत्सलः नकाररूपो नलिनो नकारयुतमन्त्रकः नकारवर्णनिलयो नन्दनो नन्दिवन्दितः नटेशपुत्रो नम्रभ्रूर्नक्षत्रग्रहनायकः नगग्रनिलयो नम्यो नमद्भक्तफलप्रदः नवनागो नगहरो नवग्रहसुवन्दितः नववीराग्रजो नव्यो नमस्कारस्तुतिप्रियः भद्रप्रदश्च भगवान् भवारण्यदवानलः भवोद्भवो भद्रमूर्ति भर्त्सितासुरमण्डलः भयापहो भर्गरूपो भक्ताभीष्टफलप्रदः भक्तिगम्यो भक्तनिधिर्भयक्लेशविमोचनः भरतागमसुप्रीतो भक्तो भक्तार्तिभञ्जनः भयकृद्भरताराध्यो भरद्वाजऋषिस्तुतः वरुणो वरुणाराध्यो वलरातिमुखस्तुतः वज्रशक्त्यायुधोपेतो वरो वक्षस्थलोज्ज्वलः वस्तुरूपो वसिध्येयो वलित्रयविराजितः वक्रालको वलयधृत् वलत्पीताम्बरोज्ज्वलः वचोरूपो वचनदो वचोतीतचरित्रकः वरदो वश्यफलदो वल्लीदेवी मनोहरः इति श्रीसुब्रह्मण्यषडाक्षराष्टोत्तरशतनामस्तोत्रम् सम्पूर्णम्।